दशमस्कन्धः अथ त्रयस्त्रिंशोऽध्यायः 33rd chapter from sloka 22 गोप्यस्फुरत्पुरटकुण्डलकुन्तलद्विङ्गण्डश्रिया सुदितहासनिरीक्षणेन आनन्दधत्य ऋषभस्य जगुकृतानि पुण्यानि तत्कररुहस्पर्शः प्रमोदाः श्रावेर्युतश्रममपोहितुमङ्गसङ्गगृष्टः सदस्तकुचकुङ्कुम रञ्जितायाः गन्धर्वपालिभिरनुद्रुत आविशद्वाः प्रातो गजीभिरभिराडिव भिन्नसेतुः सोम्यस्य लं युवतिभिः परिशिच्यमानः प्रेम्णेक्षितः प्रहसतीभिरिदस्ततोऽङ्ग वैमानिकैकुसुमवर्षिभिरीड्यमानो प्रेमे स्वयं स्वरतिरत्र गजेन्द्रलीलः ततश्च कृष्णोपवने जलस्थलः प्रसूनगन्धानिलजुष्टदिक्तटे चचार भृङ्गभ्रमदागणावृतो यथा मदच्युद्विरदः करेणुभिः एवं शशाङ्कांशु विराजिता निशाः सत्यकामो अनुरता बलागणः
त्वन्यवरुद्धसौरतः सर्वा शरत्काव्यकथारसाश्रयाः राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवान् अंशेन जगदीश्वरः कथं धर्मसेतूना भक्ता कर्ताभिरक्षिता प्रतीपम् आचरत् ब्रह्मन् परदाराभिमर्शनम् आप्तकामो यदुपतिः कृतवान् वै जुगुप्सितम् किमभिप्राय एतं नः संशयं चिन्धि सुव्रत श्रीशुक उवाच धर्मव्यतिक्रमो दृष्ट ईश्वराणां च साहसम् तेजीयसां न दोषाय वह्ने सर्वभुजो यथा नैतत्समाचरे जातु मनसापि ह्यनीश्वरः नश्यति आचरन् मौढ्यात् यथा रुद्धोक्तिजं विषम् ईश्वराणां वचः सत्यम् तथैवाचरितं क्वचित्
येषां यत् स्ववचो युक्तम् बुद्धिमान् तत्समाचरेत् कुशलाचरितेनैषा इह स्वार्थो न विद्यते विपर्ययेण वानर्थः निरहङ्कारिणां प्रभो मुदाखिल सत्त्वानां यं मत्यदिवौकसा ईशितुश्च ईशितव्यानां कुशला कुशलान्वयः यत्पादपङ्कजपरागनिषेव तृप्ता योगप्रभावविदुधाखिल कर्मबन्धाः वैरं चरन्ति मुनयोऽपि न नह्यमानाः तस्येच्छया तव पुषः कुत एव बन्धः गोपीनां तत्पतीनां च सर्वेषामेव देहिनां योऽन्तश्चरति सोऽध्यक्षः क्रीडने नेह देहभाक् अनुग्रहाय भूतानां मानुषं देहमास्थितः भजते तादृशी क्रीडा या श्रुत्वा तत्परो भवेत्
खलु कृष्णाय मोहितास्तस्य मायया मन्यमाना स्वपार्श्वस्थान् स्वान् स्वान् दारान् व्रजौकसः ब्रह्मरात्र उपावृत्ते वासुदेवानुमोदिताः अनिच्छन्त्यो ययुर्गोप्यः स्वगृहान् भगवत्प्रियाः क्रीडितं व्रजवधूभिरिदं च विष्णोः श्रद्धान्वितो अनुशृणुयात् अथ वर्णयेद्यः भक्तिं परा भगवती प्रतिलभ्य कामम् हृद्रोगमाश्वपहिनोत्यचिरेण धीरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडा वर्णनं नाम त्रयस्त्रिंशोऽध्यायः